अथातो गर्भव्यापदं शारीरं व्याख्यास्यामः इति हस्माहुरात्रेयादयो महर्षयः। गर्भिण्याः परिहार्याणां सेवया रोगतोऽथवा पुष्पे दृष्टेऽथवा शूले बाह्यान्तस्निग्धशीतलम् सेव्यां भोजहिमक्षीरिवल्ककल्काज्जलेपितान् धारयेद्योनिबस्तिभ्यामार्द्रान् पिचुनक्तकान् शतधौतघृताक्तान् स्त्रीन् तदम्भस्य वगाहयेत् ससिताक्षौद्रकुमुदकमलोत्पलकेसरम् लिह्याच्छीरघृतं खादेच्छृङ्गाटककसेरुकम् पिबेत्कान्ताब्जशालूकबालोदुम्बरवत्पयः श्रुतेन शालिकाकोलीद्विबला मधुकेक्षुभिः पयसा रक्तशाल्यन्नमद्यात्समधुशर्करम् रजाङ्गलैः शुद्धिवर्जम् चास्रोक्तमाचरेत् असम्पूर्णत्रिमासायाः प्रत्याखाय प्रसाधयेत् आमान्वये च तत्रेष्टं शीतं रूक्षोपसंहितम् उपवासो घनो क्षीरगुडोच्चरलुधान्यकाः दुरालभापरपटकचन्दनातिविषाबलाः क्वथिताः सलिलेपानन्तृणधान्यानि भोजनम् मुद्गादियूषैरामेतुजिते स्निग्धादिपूर्ववत् गर्भे निपतिते तीक्ष्णं मद्यं सामर्थ्यतः पिबेत् गर्भकोष्ठविशुद्ध्यर्थमर्तिविस्मरणाय च लगणापञ्चमूलेन रूक्षां पेयान् ततः पिबेत् पेयाममद्यपाकल्के साधितां पाञ्चकौलिके बिल्वादिपञ्चकक्वाथे तिलोद्दालकतण्डुलैः मासतुल्यदिनान्येवं पेयादिः पतिते क्रमः लगौरस्नेहलवणोदीपनीययुतो हितः दोषधातुपरिक्लेदशोषार्थं विधिरित्ययम् स्नेहान्नबस्तयश्चोर्ध्वं बल्यदीपनजीवनाः सञ्जातसारे महति गर्भे योनिपरिस्रवात् वृद्धिमप्राप्नुवन् गर्भः कोष्ठे तिष्ठति सस्फुरः उपविष्टकमाहुस्तं वर्धते तेन नोदरम् शोकोपवासरूक्षाद्यैरथवा योन्यतिस्रवात् वाते धृकृशः शुष्येद्गर्भो नागोदरन्तु तम् उदरं वृद्धमप्यत्र हीयते स्फुरणञ्चिरात् तयोर्बृंहणवातघ्नमधुरद्रव्यसंस्कृतैः घृतक्षीररसैस्तृप्तिरामगर्भांश्च खोदयेत् तैरेव च सुभिक्षायाः क्षोभणं यानवाहनैः लीनाख्युरेष्येन गोमत्स्योत्क्रोशबर्हिजाः रसा बहुघृता देयामाशमूलकजा अपि बालबिल्वन्तिलान्माशान् सक्तूंश्च पयसा पिबेत् समेद्यमांसं मधुवाकट्यभ्यङ्गं च शीलयेत् हर्षयेत् सततं चैनामेवं गर्भः प्रवर्धते पुष्टो यथा वर्षगणैः कृच्छ्राज्जायेत नैव वा उदावर्तन्तु गर्भिण्या स्नेहैराशुतराञ्जयेत् योग्यैश्च बस्तिभिर्हन्यात् सगर्भां स हि गर्भिणीम् गर्भेति दोषोपचयादपथ्यैर्दैवतोऽपि वा मृतेन्तरुदरं शीतं स्तब्धं धातं भृशव्यथम् गर्भास्पन्दोभमतृष्णाकृच्छ्रादुच्छ्वसनं क्लमः अरतिस्रस्तनेत्रत्वमावीनामसमुद्भवः तस्यां बुसिक्तायाः पिष्ट्वा योनिं प्रलेपयेत् गुडं किण्वं सलवणं तथान्तः पूरयेन्मुहुः घृतेन कल्कीकृतया शाल्मल्यतसि पिच्छया मन्त्रैर्योगैर्जरायुक्तैर्मूढगर्भो न चेत्पतेत् अथापृच्छयेश्वरं वैद्यो यत्नेनाशुतमाहरेत् हस्तमभ्यज्य योनिं च साज्यशाल्मलिपिच्छया हस्तेन शक्यन्तेनैव गात्रं च विषमं स्थितम् आञ्छनोत्पीडसम्पीडविक्षेपोत्क्षेपणादिभिः आनुलोम्यसमाकर्षेद्योनिं प्रत्यार्जवागतम् हस्तपादशिरोभिर्यो योनिं भुग्नः प्रपद्यते पादेन योनिमेकेन भुग्नोऽन्येन गुदञ्च यः विष्कम्भौ नामतौ मूढौ शस्त्रधारणमर्हतः मण्डलाङ्गुलिशस्त्राभ्यां तत्र कर्म प्रशस्यते वृद्धिपत्रं हि तीक्ष्णाग्रन्न योनाववचारयेत् पूर्वं शिरः कपालानि धारयित्वा विशोधयेत्
कक्षोरस्तालुचिबुकप्रदेशेऽन्यतमे ततः समालम्ब्य दृढं कर्षेत् कुशलो गर्भशङ्कुना अभिन्नशिरसन्त्वक्षिकूटयोर्गण्डयोरपि बाहुञ्छित्वांसक्तस्य वाताध्मातोदरस्य तु विदार्यकोष्ठमन्त्राणि बहिर्वासन्निरस्य च कटीसक्तस्य तद्वच्च तत्कपालानि धारयेत् यद्यद्वायुवशादङ्गं सज्जेद्गर्भस्य खण्डशः तत्तच्छित्वा हरेत् सम्यग्रक्षेन्नारीं च यत्नतः गर्भस्य हि गतिं चित्रां करोति विगुणो निलः तत्रानल्पमतिस्तस्मादवस्थापेक्षमाचरेत् छिन्द्याद्गर्भन्न जीवन्तं मातरं स हि मारयेत् सहात्मना न चोपेक्ष्यः क्षणमप्यस्तजीवितः योनिसंवरणभ्रंशमक्कल्लश्वासपीडिताम् पूत्युद्गारां हिमाङ्गी च मूढगर्भां परित्यजेत् अथापतन्तीमपरां पातयेत् पूर्ववद्भिषक् एवं निर्हृतशल्यान् तु सिञ्चेदुष्णेन वारिणा दद्यादभ्यक्तदेहायै योनौ स्नेहपिचुन्ततः योनिर्मृदुर्भवेत्तेन शूलं चास्याः प्रशाम्यति दीप्यकातिविषारास्नाहिङ्ग्वेला पञ्चकोलकात् चूर्णं स्नेहेन कल्क्वाक्वाथं वा पाययेत्ततः कटुकातिविषापाठाशाकत्वघ्हिङ्गुतेजिनीः तद्वच्च दोषस्यन्दार्थं वेदनोपशमाय च त्रिरात्रमेवं सप्ताहं स्नेहमेव ततः पिबेत् सायं पिबेदरिष्टं च तथा सुकृतमासवम् शिरीषककुभक्वाथपिचूञ्योनौ विनिक्षिपेत् उपद्रवाश्च यन्ये सुस्तान् यथा स्वमुपाचरेत् पयोवातहरैः सिद्धं दशाहं भोजने हितं रसो दशाहं च परं लघुपथ्याल्पभोजना स्वेदाभ्यङ्गपरा स्नेहान् बलातैलादिकान् भजेत् ऊर्ध्वं चतुर्भ्यो मासेभ्यः साक्रमेण सुखानि च बलामूलकषायस्य भागाः षट्पयसस्तथा यवकोलकुलत्थानां दशमूलस्य चैकतः निष्क्वाथभागो भागश्च तैलस्य तु चतुर्दशः द्विमेदादारुमञ्जिष्ठा काकोलीद्वयचन्दनैः सारिवाकुष्ठतगरजीवकर्षभसन्धवैः कालानुसार्या शैलेयवचा गुरुपुनर्नवैः अश्वगन्धावरीक्षीरशुक्लायष्टीवरारसैः शताः शून्येलात्वक्पत्रैश्लक्ष्णकल्कितैः पक्वं मृद्वग्निना तैलं सर्ववातविकारजित् सूतिकाबालमर्मास्थिहतक्षीणेषु पूजितम् ज्वरगुल्मग्रहोन्मादमूत्राघातान्त्रवृद्धिजित् धन्वन्तरेरभिमतं योनिरोगक्षयापहम् बस्तिद्वारे विपन्नायाः कुक्षिः प्रस्पन्दते यदि जन्मकाले ततः शीघ्रं पाटयित्वोद्धरेच्छिशुम् मधुकं शाकबीजं च पयस्यासुरदारु च अश्मन्तकः कृष्णतिलास्ताम्रवल्ली शतावरी वृक्षादनीपयस्याचलतासोत्पलसारिवा अनन्तासारिवारास्ना पद्मा च मधुयष्टिका बृहतीद्वयकाश्मर्यक्षीरिशुङ्गत्वचा घृतम् पृश्निपर्णीबलाशिग्रुष्वदंष्ट्रा मधुपर्णिका शृङ्गाटकं विसन्द्राक्षाकसेरुमधुकं सिता सप्तैतान् पयसा योगानर्धश्लोकसमापनान् क्रमात् सप्तसु मासेषु गर्भे स्रवति योजयेत् कपित्थबिल्वबृहतीपटोलेक्षुनिदिग्धिकात् मूलैः श्रुतं प्रयुञ्जीतक्षीरं मासे तथाष्टमे नवमे सारिवानन्तापयस्या मधुयष्टिभिः योजयेद्दशमे मासि सिद्धं क्षीरं पयस्यया अथवा यष्टिमधुकनागरामरदारुभिः अवस्थितं लोहितमङ्गनायावातेन गर्भं ब्रुवतेन भिज्ञाः गर्भाकृतित्वात् कटुकोष्णतीक्ष्णैः श्रुते पुनः केवल एव रक्ते गर्भं जडाभूतहृतं वदन्ति मूर्तेन दृष्टं हरणं यतस्तैः ओजोषणत्वादथवा व्यवस्थैर्भूतैरुपेक्ष्येत न गर्भमाता इति श्रीवैद्यपतिसिंहगुप्तसूनुः श्रीमद्वाग्भटविरचितायामष्टाङ्गहृदयसंहितायां
द्वितीये शारीरस्थाने गर्भव्यापन्नाम द्वितीयोऽध्यायः।